now we will move on to Professor Vishnupada Mahapatra, Professor and Head of the Department of Nyaya Vaisheshika, Sri Lal Bahadur Shastri Rashtriya Sanskrit Vidyalaya, New Delhi. His topic is Nyaya Shastre Acharya Vachaspati Mishrasya Vadanam, Vachaspati Mishra's contributions to Nyaya Darshana. I will give a small introduction to Professor Vishnupada Bhattacharya ji, Professor and Head of the Department of Nyaya Vaisheshika, Sri Lal Bahadur Shastri Rashtriya Sanskrit Vidyapita, New Delhi. Professor Vishnupada Mahapatra is presently the Professor and Head of the Department at the Department of Nyaya Vaisheshika, Sri Lal Bahadur Shastri Rashtriya Sanskrit Vidyapita, New Delhi. He has studied Nyaya Vaisheshika Shastra and Darshana Shastra under a number of teachers, including Professor Vasishtha Tripathi, Professor Rampujan Pandey, Professor Rajaram Shukla, and Professor Sudhakar Dikshit, among others. He has published more than 50 research articles and 8 books. He regularly presents at national and international seminars and conferences and has guided many students in PhD. Professor Mahapatra has received many awards, including Maharshi Badarayan Vyas Samman, President Award in 2015, Vidvat Bhushan Award by Kashi Vidvat Parishad in 2017, and Abhinandan Samman from Government Sanskrit Mahavidyalaya Sikkim in 2016. Pranam Sir, Professor Vishnupada Mahapatra ji, over to you now. हाँ सर, ध्वनि श्रूयते? श्रूयते श्रूयते। स्पष्टं श्रूयते। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। मुखं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानंद माधवम्। विद्या संजदयोद्रेकाद् अविद्या रजनीक्षये जदुदेति नमस्तस्मै कस्मैश्चित् विशतास्तिषे। तत्र कार्यक्रमस्य संयोजकाः आचार्याः नितिन श्रीधर महोदयाः, कार्यक्रमस्य संचालकाः आचार्याः। नाम तु मया न श्रुतं यद्वा भवतु, अत्र ये प्रत्यक्षरूपेण परोक्षरूपेण जो समवेताः सर्वान् अभिवन्द्य प्रणम्य च न्यायशास्त्रे वाचस्पतिमिश्रस्य यद् अवदानं विद्यते तादृशं विषयं पुरस्कृत्य किञ्चित् अत्र उपस्थाप्यते। वस्तुतः भारतीय दर्शनेषु न्यायशास्त्रस्य प्राधान्यं स्वीक्रियते, यतोहि तत्र आभानकमपि श्रूयते काणादं पाणिनीयं च सर्वशास्त्रोपकारकम् इति। किमर्थमिति? यतोहि न्यायशास्त्रं प्रति अक्षपादीय न्यायशास्त्रस्य उपकारकत्वेपि शास्त्रान्तरेषु अपि पदार्थानाम् अर्थाबोधनाय न्यायशास्त्रस्य उपयोगित्वं विद्यते इति हेतुः अस्माभिः तत्र न्यायशास्त्रस्य प्राथम्यं स्वीक्रियते। तदपि आचार्यैः कौटिल्यैरपि तथा उक्तं प्रदीपः सर्वविद्यानाम् उपायः सर्वकर्मणाम् आश्रयः सर्वधर्माणां शश्वत अन्विखिकी मता। अर्थात इदं यत् न्यायशास्त्रं विद्यते तत् प्रदीपभूतं भवति, सर्वकर्मणामपि उपायभूतं भवति इति तैः संसूचितं। तद्वदपि मोहं रुणद्धि विमलीकुरुते च बुद्धिं सूते च संस्कृत पदव्यवहार शक्तिं शास्त्रांतरभ्यसन योग्यतया जुनक्ति तर्कश्रमो किमिहोपकार तर्कश्रमो नतनुते कमिहोपकारकम् इति यत् विश्वादर्शन चंपू काव्यकारैः यदुक्तं तदपि अस्माभिः अत्र परिलक्षितं विद्यते। यद्वा भवतु, आचार्याणां वाचस्पतिमिश्राणां विषयता जन्म मिथिला प्रदेशे एव, तत्र थाडी इति ग्रामे एव तेषां जन्म अभूत्।
एतेषां वाचस्पति मिश्राणां गुरो आसन् त्रिलोचनः पंडितः इति अस्माभिः शास्त्र अभ्यासेन प्राप्यते। तद्वद् एतेषाम् आचार्याणाम् इदमपि वैशिष्ट्यमस्ति यत् एतेषां न केवलं न्यायशास्त्रे गति अपितु सर्वेषु शास्त्रेषु एतेषां गति अस्माभिः अवलोक्यते। अतएव दर्शनादि शास्त्रेषु एतेषां वैशिष्ट्यम् अभिलक्ष्य अस्माभिः सर्वतंत्र स्वतंत्र इति वक्तुं शक्यते। एतेषां जन्म काल विषये तु एतेषां न्यायसूची निबंध ग्रंथे अस्माभिः प्राप्यते। न्यायसूची निबंधो असौ अकारी सुधीयामुदे श्री वाचस्पति मिश्रेण वस्वंक वसुवत्सरे। एतेन ज्ञायते वसु शब्देन अस्माकं भारतीय संप्रदाये अष्टौ वसवः सन्ति। अंकपदेन तु 9 अंकाः विद्यन्ते। एवञ्च वसुपदेनापि तत्र 8 संख्याया एव ग्रहणं भवति। अनेन क्रमेण अस्माभिः अत्र वक्तुं शक्यते 898 इति वक्तुं शक्यते। एतेषां समयकाल विषये तु स्वयमेव न्यायसूची ग्रंथे आचार्यैः तत्र उक्तम्। एतेषां या कृति विद्यते कृति विषयेपि अस्माभिः सांख्य तत्व कौमुदी इति ग्रन्थः सांख्य विषयम् आधारीकृत्य लिखितं। पुनः भामती इति टीकापि वेदांत प्रस्थानं ब्रह्मसूत्रस्य जो शाङ्करभाष्यमस्ति तदुपरि तैः भामती टीका लिखिता। एवञ्च मंडन मिश्रस्य ग्रन्थोपरि तैः न्यायकलिका इति न्यायकणिका इति वक्तुं शक्यते। एवञ्च न्यायशास्त्रम् उदरीकृत्य ग्रन्थद्वयं तैः निर्मितम्। एकं भवति टीकाग्रन्थः, अपरञ्च न्यायसूची निबन्धग्रन्थः। तत्र अस्माभिः न्यायशास्त्रस्य या परंपरा विद्यते तस्यां परंपरायाम् आदौ सूत्रग्रन्थः अस्माभिः प्राप्यते। अक्षपाद गौतमस्य यो हि सूत्रग्रन्थः विद्यते तस्मिन् ग्रन्थे 5 अध्यायाः सन्ति। 5 अध्यायेषु प्रति अध्यायेषु वा प्रति अध्यायं तत्र तु आह्निकद्वयं विद्यते। अनेन क्रमेण तत्र 10 आह्निकात्मकं 5 अध्यायात्मकं च अयं सूत्रग्रन्थः विद्यते। तत्र सूत्रग्रन्थे विशेषतः प्रमाण प्रमेय इत्यादि सूत्रम् आरभ्य यथोक्ता हित्वाभासाश्च इति पर्यन्तं यानि सूत्राणि सन्ति, अर्थात तत्रापि विशेषतः अस्माभिः वक्तुं शक्यते 28-500 इति यानि सूत्राणि विद्यन्ते तेषां सूत्रग्रन्थानामपि उपरि भाष्यकारैः विशेषतः भाष्याणैः तत्र किं कृतं, तत्र भाष्यं विरचितं। पुनः भाष्यग्रन्थस्य उपरि भारद्वाजैः उद्योतकरैः तत्र वार्तिकग्रन्थः निर्मितः। पुनः वार्तिकग्रन्थस्य उपरि अनेन आचार्येण वाचस्पतिमिश्रेण तत्र न्यायतात्पर्य टीकाग्रन्थः निर्मितः इति अस्माभिः परिलक्ष्यते। पुनः तेनापि तेषां मनसि सन्तुष्टि न जाता। एतदुपरि सूत्रग्रन्थम् आधारीकृत्य न्यायसूत्राणां सूचीं संकलयितुं सूचीनिबन्धः न्यायसूचीनिबन्धः इति ग्रन्थः अपि तैः निर्मितः। तत्र अस्माभिः एवं चिन्तयितुं शक्यते प्रमाण प्रमेय संशय प्रयोजन दृष्टांत सिद्धांत अवयवतर्क निर्णय बाद जल्प वितंडाहित्वाभास चलजाति निग्रह स्थानानां तत्वज्ञानात् निःशेषाधिगम इति यत् सूत्रकारे उक्तं। ये अस्य सूत्रस्य उपरि भाष्यस्य वार्तिकस्य टीकाग्रन्थस्य पुनश्च उदयनाचार्यस्य परिशुद्धि ग्रन्थस्य का आवश्यकता, तदर्थं तैः आचार्यैः तत्र मूलेव उक्तं यत् तु अस्माभिः श्रुतं वैदिकानाम् उपरि तु बौद्धानां यो हि पराक्रम आसीत् तेषां पराक्रमाणां निरसनाय विशेषतः
दिग्नाग प्रभृतय ये आचार्या बौद्ध आचार्या आसन् तेषां या मति आसीत् तत्तु वैदिक संप्रदायं परित्यज्य वा वैदिक सिद्धान्तं परित्यज्य तत्र कुतर्क निबन्धनेन एव तेषां निबन्धनम् आसीत्। तेषां यो हि पराक्रमः आसीत् तान् पराक्रमान् निरसितुं विशेषतः वार्तिककारेऽपि एवञ्च तात्पर्यटीकाकारेऽपि वाचस्पतिमिश्रैः तथा कृतं सजुक्तिपुरस्सरेण तस्य ग्रन्थस्य आलोडनं तैः आचार्यैः कृतं। तत्र यदि अस्माभिः अवलोक्यते प्रथमसूत्रस्य प्रारम्भे भाष्यकारैः यदुक्तं प्रमाणतो अर्थप्रतिपत्तौ प्रवृत्तेः सामर्थ्यात् अर्थवत् प्रमाणमिति यत् सूत्रं तैः उक्तम् अर्थात् प्रमाणतो अर्थस्य प्रतिपत्ति अर्थप्रतिपत्तौ च जिहासा इप्सा रूपा या प्रवृत्ति भवति प्रवृत्तेः सामर्थ्यात् प्रमाणम अर्थवान भवति इति यद भाष्यकारैः सूचितं तं तां पंक्तिम उदरीकृत्य यद्यपि टीकाकारैः वार्तिककारैः किमपि तत्र उपलब्धि साधनं वा उपलब्धि हेतु प्रमाणमिति प्रमाणलक्षणं प्रोक्तं तथापि तत्र वाचस्पतिमिश्रैः एवम् उक्तं यत् प्रमाणस्य प्रमाणत्वं वा प्रामाण्यं कथं ग्रहीतुं शक्यते तस्य दिग्दर्शनं तैः यतः नैयायिकानां या परतप्रामाण्यवादः यो हि प्रामाण्यवादः विद्यते तं प्रामाण्यवादम् उदरीकृत्य अपि अत्रापि वाचस्पतिमिश्रैः संसूचितं यथा तु अस्माभिः ग्रन्थान्तरे अवलोक्यते प्रामाण्यं न स्वतोग्राह्यं संशयानुपपत्तितः इति यदुक्तम् अर्थात् स्वतःप्रामाण्य ग्रहणेन अनभ्यासदशापन्न काले यो हि संशय उदेति तस्य संशयस्य कथं संग्रह कर्तुं शक्यते तदर्थं परतप्रामाण्यवादः अर्थात् समर्थ प्रवृत्ति हेतुना एव ज्ञानस्य प्रामाण्यं ग्राह्यमिति तैः तत्र प्रथम भाष्य पंक्ति विवरणावसरे अर्थात् भाष्यस्य उपरि या वार्तिककाराणां यो हि आशय विद्यते तस्य विवरणावसरे तैः तत्र संकेतितम्। एवञ्च तत्र प्रमाणानां तत्त्वज्ञाना निःश्रेयसाधिगम इति यद् अस्माभिः प्राप्यते तत्र नैयायिकानां या दृष्टि भवति अर्थात् नव्यनैयायिकेषु यो हि तत्त्वचिन्तामणि ग्रन्थकारः विद्यते अस्माकम् आचार्यः गङ्गेशोपाध्यायः मिथिलादेशीयः सोऽपि मिथिलादेशीयः तेषां या प्रथमं यत् प्रामाण्यवादस्य निरूपणप्रसङ्गे यत् तैः भाषितम् अर्थात जगदेव दुःख पंक निमग्नम उद्दिधीर्षु इति यत् व्याख्यानं तैः प्रदत्तं तत्र अत्रापि मन्ये तु तत्र वाचस्पतिमिश्राणामेव गङ्गेशस्य उपरि प्रभावोऽपि दरीदृश्यते। किमर्थम् इति चेत् अस्माभिः अत्र किं प्राप्यते मूले तु अस्य ग्रन्थस्य विवरणावसरे अर्थात् टीकाग्रन्थस्य विवरणावसरे वाचस्पतिमिश्रैः तथापि उक्तं दुःखपङ्का निमग्नानामेव उद्दीर्षु यद् वाक्यं तद् उक्तं तद् वाक्यस्य स्फुरणमपि आचार्यैः गङ्गेशोपाध्यायैरपि स्वीय प्रामाण्यवाद प्रकरणे उक्तमिति मन्ये तु वाचस्पतिमिश्राणां प्रभावः मन्ये तु नव्यन्यायेऽपि तथा अस्माभिः अवलोक्यते। एवञ्च एवं वक्तुं शक्यते तत्र जगत्पदस्य विचारः तु आचार्यैः पूर्वाचार्यैः तत्र अत्र उपस्थापितं परन्तु अस्माकं सिद्धान्ते जो हि जगत्पदेन संसार गृह्यते यदि संसार गृह्यते तर्हि संसार मध्ये तु चेतनस्य एवञ्च अचेतनस्य अर्थात् चेतनाचेतनयोः उभयोः ग्रहणं भवति इति यद् अस्ति तर्हि किम् अचेतनस्यैव मुक्तिः भवितुमर्हति वा इति जिज्ञासायां यथा तु रघुनाथशिरोमणिकारैः तथा उक्तं जगत्पदं तु संसार्यात्मजातमिति यथा उक्तं तथैव अत्रापि वाचस्पतिमिश्रैः स्ववार्तिकटीकाग्रन्थेऽपि तत्र संसूचितम् अत्र संसार्यात्मजातम् एव जगत्पदार्थः ग्राह्यः अर्थात् ये मुक्तात्मा सन्ति तेषामपि मुक्ति न भवतु अचेतनानामपि मुक्तेः आकांक्षा न भवतु सूत्रकाराणां परन्तु यत्र रागद्वेषादि ग्रसिताः ये जनाः सन्ति एवं च दुःखपङ्के निमग्नाः ये जनाः सन्ति तेषाम् उद्धरणाय एव अत्र न्यायशास्त्रस्य प्रवृत्ति इति तथापि तैः वाचस्पतिमिश्रैः तु टीकाग्रन्थे सूचितम्। एवं च तत्र
एतेषां तत्त्वज्ञानादिति हेतु इति यद् वाक्यमस्ति तत्रापि तत्र ज्ञायते अनेन इति ज्ञानमिति अर्थात् येन साधनेन ज्ञानस्य उपलब्धि भवति तदपि तैः तत्र सूचितं सूत्रस्य व्याख्यानावसरे टीकाकारी इदमपि मन्येतु आचार्याणां वैशिष्ट्यं आभजते अनेन रूपेण वाचस्पति मिश्राणां तु न्यायशास्त्रे तु अवदानम् अर्थात् दिग्नाग प्रभृति जे बौद्ध नैयायिका आसन् तेषां मत निराकरणाय वाचस्पति मिश्राणां यद् अवदानं तद् अवदानम् आलोक्य एवमपि वक्तुं शक्यते तत्र मन्येतु उदयनाचार्यैः तथा उक्तं तत्र परिशुद्धिग्रन्थस्य निरूपणावसरे भवसावधान वाचस्पते वचसि न स्खलि तथैते यद् उक्तं तेन मन्ये वाचस्पति मिश्रस्य यद् वचनमस्ति तद् वचनं कदापि स्खलनं न भवेत् तम् उररि मनसि निधाय एव तादृश विचारः वक्तव्य इति उदयनाचार्यैरपि तथा स्वीकृतं अनेन एवं वक्तुं शक्यते वाचस्पति मिश्राणां कीदृशम् अवदानं न्यायशास्त्रे वर्तते एवञ्च तत्र अन्यदपि अस्माभिः नव्यन्यायग्रन्थस्य प्रामाण्यवाद प्रकरणे यदा अस्माभिः अवलोक्यते तत्रापि तैः किं कृतं तत्र उक्तं जे सर्वेषाम् अपि शास्त्राध्ययनं भवतु अर्थात् दुःखपङ्कनिमग्नेषु अन्येषां वर्णानामपि ग्रहणं भवितुम् अर्हति तर्हि तत्र अन्येषां वर्णानां यदि ग्रहणं भवति तत्र तु स्त्रीशूद्रौ नाधीयेताम् इति यद् आभाणकम् अस्माभिः श्रूयते तत्रापि तैः तत्र खण्डनं कृतं रघुनाथशिरोमणिना यदुक्तं यत् सर्वेषामेव अत्र अधिकारः परन्तु विशिष्टशरीरम् अवाप्य यदि शास्त्राध्ययने प्रवृत्तिर्भवेत् तत्र न काचित् विचिकित्सा परन्तु यदि शरीरम् अवाप्य एव शास्त्राध्ययने प्रवृत्तिर्भवति तेन मोक्षोऽपि भवति तेन यदि क्लेशः भवति प्रत्यवाय मुनेः प्रत्यवायो भवति चेत् तादृश प्रत्यवाय निरसितुं मुनेः योगसमाधि एव तत्र कारणम् एतदपि तत्र रघुनाथशिरोमणिपादैः स्वीय व्याख्यानप्रसङ्गे तथा उक्तं गदाधरभट्टाचार्यैरपि तथा स्वीकृतं तथैव तत्र उक्तं समाददति टीकाकारैः अन्यथा इत्यनेन वाक्येन अस्माभिः तत् परिज्ञातुं शक्यते एवञ्च अन्यदपि वक्तुं शक्यते वाचस्पति मिश्रस्य अवदानविषये यदा तु अस्माभिः तत्र तत्त्वज्ञान निःश्रेषाधिगम इति उक्तं तत्र भाष्यकारैः पृष्टं किं तत्त्वज्ञानेन साक्षात् मुक्तिर्भवति उत वा अन्य कश्चित् व्यापारेण तत्र मुक्तिर्भवति इति जिज्ञासायां तथा उक्तं तत्र साक्षादेव तत्त्वज्ञानेन मुक्तिर्न भवति अपि तु तत्त्वज्ञानेन मिथ्याज्ञानादीनाम् अपाय भवति तदर्थं द्वितीयसूत्रस्य तत्र प्रवृत्तिर्भवति दुःखजन्म प्रवृत्तिदोष मिथ्याज्ञानानाम् उत्तरोत्तरापाये तदनन्तरापायद अपवर्ग इति यद् द्वितीयं सूत्रमस्ति तस्यापि विवरणं मन्येतु भाष्यकारैः तु कृतम् आत्मनि अनात्मत्वबुद्धि अनात्मनि आत्मत्वबुद्धि इत्यादिकं यद् मिथ्याज्ञानं भवति तस्य विचारः भाष्यकारैः कृतं पुनश्च तत्र संकेतरूपेण वार्तिककारैरूपे कृतमपि परन्तु टीकाकारैः तत्र तु बहुधा प्रयासेन मिथ्याज्ञानस्य कीदृशं लक्षणं भवति एवञ्च यथार्थज्ञानस्यापि कीदृशं लक्षणं भवितुम् अर्हति यथा तु अस्माभिः तद्वति तत्प्रकारक अनुभवः इति वक्तुं शक्यते तद्वत् एव तत्रापि तैः सतश्च सद्भावो असतश्च असद्भावः इति भाष्यकारस्य या उक्तिः अस्ति तद्रीत्या एव तत्र विवेचनं कृतम् अस्माकम् आचार्याः वाचस्पतिमिश्रमहोदयाः तेन मन्येतु वाचस्पतिमिश्राणामपि तत्र विचारसरण्यामपि तेषां तत्र योगदानं तत्र विद्यते एवञ्च तत्र विषयतः अस्माभिः एकमपि नवीनं तत्त्वं तत्र प्राप्तुं शक्यते यत्र प्रत्यक्षस्य लक्षणं प्रत्यक्षप्रमाणस्य लक्षणं वा प्रमाणस्य सूत्रकारे यत् प्रमाणशब्दस्य उल्लेखः कृतः तत्र प्रमाणविभागविषये तत्र तैः किं कृतं प्रत्यक्षानुमान उपमान शब्दाः प्रमाणानि इति यत् सूत्रं सूत्रकारैः सूत्रितं तत्रापि मन्येतु आचार्यैः अर्थात् सूत्रकारैः वा भाष्यकारैः किमर्थम् अत्र
प्रमाणचतुष्टयस्य ग्रहणं भवति। यतो हि सामान्यलक्षणं विना विशेष जिज्ञासा अनुदयात् आदौ सामान्यलक्षणं वक्तव्यमासीत्, तदनन्तरं तु विशेषलक्षणस्य वक्तव्यमासीत् इति मनसि या जिज्ञासा भवति, तस्या जिज्ञासाया अपाकरणाय किं कर्तव्यं तदुपरि मन्ये तु भाष्यकारे वा वार्तिककारे तथा किमपि नोक्तं, परन्तु वाचस्पतिमिश्रै तत्र एकम् एव नवीनं तत्त्वं तत्र प्रकाशितं, सूत्राणां बहुअर्थसूचनादिति यद् भामत्यामपि अवलोक्यते, तथैव वार्तिकटीकाग्रन्थेऽपि अस्माभिः अवलोक्यते सूत्राणां बहुअर्थसूचनात्। अर्थात् व्युत्पत्तिवैचित्र्येण सूत्राणां अर्थान्तरमपि ग्रहीतुं शक्यते। तस्य प्रमाणम् अपि प्रमाणयति अग्रे दशमशताब्द्यां तु मन्ये तु जयन्तभट्टाचार्यैः एकेनानेन सूत्रेण द्वयं चाह महामुनि प्रमाणेषु चतुस्सङ्ख्यं तथा सामान्य लक्षणम्। अर्थात प्रमीयते अनेन इति करणव्युत्पत्त्या यदि ल्युट् प्रत्यय प्रपूर्वक मा धातुत्तर ल्युट् प्रत्यय स्वीक्रियते तर्हि प्रमाण शब्दस्य प्रमा साधनम् एवं च प्रमीयते इति प्रमा शब्दस्य यदि भावव्युत्पत्ति स्वीक्रियते तेन प्रमा शब्दस्य अर्थ भवति प्रमा इति यथार्थ ज्ञानं भवति। अनेन क्रमेण तत्र व्युत्पत्ति वैचित्र्येण प्रमाकरणं प्रमाणमिति प्रमाण सामान्य लक्षणमपि धर्तुं शक्यते। अर्थात् सूत्राणां बहुअर्थ सूचनादिति यद् तत्र वार्तिक टीकाकारैः अर्थात् वाचस्पतिमिश्रैः यत् सूचितं तेन अत्र अस्माभिः व्युत्पत्ति वैचित्र्येण प्रमाकरणं प्रमाणमिति प्रमाण सामान्य लक्षणमपि परिष्कर्तुं वा धर्तुं शक्यते इति मन्ये तु इदं यद् नवीनं चिन्तनम् आचार्यै वाचस्पतिमिश्रैः तत्र प्रदत्तम् अनेन मन्ये तु न केवलं न्यायशास्त्रे तेषाम् अवदानम् अपि तु अन्येषु शास्त्रेषु अपि शास्त्रान्तरेषु अपि तेषाम् अवदानं विद्यते। मन्ये तु एतद् अभिलक्ष्य तत्र साङ्ख्यकारिकायामपि तैः विवरणावसरे तैः उक्तं तत्र प्रमाणाधीना एव प्रमेयस्य सिद्धिर्भवति। परन्तु एतेषाम् आचार्याम् इदमेव वैशिष्ट्यं यदा तु तत्र साङ्ख्यतत्त्वकौमुदी ग्रन्थम् उदरीकृत्य विचारः क्रियते तदा तैः किं कृतं तत्र सत्कार्यवादस्य स्थापनं। पुनः न्यायशास्त्रे यदा तु तत्र प्रत्यभाव प्रकरणे अर्थात् अभावात् भावोत्पत्ति इत्यादिकं यद् बौद्धानां या सम्मति अस्ति अर्थात् असतः एव असतोत्पत्ति इति यद् उक्तम् अस्ति तत् तेषाम् आचार्याणां बौद्धानां सतः सज्जायते असतः असज्जायते पुनः सतः असज्जायते इति नैयायिकानां यो हि सिद्धान्त विद्यते तेषां सिद्धान्तानामपि विवरणं तैः अत्र प्रत्यभाव प्रकरणे अर्थात् तत्र मन्ये तु तृतीय अध्यायस्य तत्र प्रथमान्निके द्वितीयान्निके च द्वितीयान्निके एव एतेषाम् आचार्याणां विवरणम् अस्माभिः प्राप्तुं शक्यते। पुनश्च एतेषां तत्र प्रमाणविषयेपि एकं विशिष्टम् अवदानं विद्यते यत् प्रत्यक्षस्य यद् लक्षणं विद्यते इंद्रियार्थ सन्निकर्षोत्पन्नं ज्ञानम् अव्यपदेश्यम् अव्यविचारि व्यवसायात्मकं प्रत्यक्षमिति यत् प्रत्यक्षलक्षणं सूत्रकारे उक्तं तत्रापि इंद्रियार्थ सन्निकर्षस्य अर्थात् तत्र लौकिक सन्निकर्षस्य यो हि षड्विधत्वम् अस्माभिः स्वीक्रियते संयोगः संयुक्तः समवायः संयुक्त समवेत समवायः समवाय समवेत समवाय विशेषण विशेष्य भाव भेदेन यो हि षड्विधः सन्निकर्षः अस्माभिः अत्र अवधार्यते ग्रन्थान्तरेषु तत्रापि प्रथमतया तत्र वार्तिककारे षोडश सन्निकर्षाः भवन्ति इति तैः संसूचितं वार्तिकग्रन्थे। परन्तु तत्र वाचस्पतिमिश्रैः तत्र एकवारं तत्र संसूचितं तत्र लौकिकसन्निकर्षत्वेन एतेषामेव परिगणनं भवतु परन्तु तत्र अलौकिकसन्निकर्षस्यापि तत्र संकेतः तैः संकेतरूपेण तत्र वार्तिकग्रन्थे टीकाग्रन्थे तैः उल्लिखितं। मन्ये तु एतदपि नव्यनैयायिकानां कृते तु प्रथमतया अस्माभिः अवगन्तुं शक्यते नवन्नव्यन्यायस्य छाया यद्यपि अस्माभिः उच्यते न्यायशास्त्रस्य या परंपरा विद्यते तत्र परंपराद्वयेषु
मन्ये तु नव्य परंपरायां तु उदयना तत्र गंगेशोपाध्यायतः अस्माभिः स्वीक्रियते, परन्तु तस्य मूलभूत स्तंभ भवति उदयनाचार्यस्य कुसुमाञ्जलि इत्यादि ग्रन्थः। तत्रैव नव्यन्यायस्य उद्भवः आसीत्, परन्तु विकास मुखेन तु तत्र गंगेशोपाध्यायस्य एव वक्तुं शक्यते। यद्वा भवतु तत्र आचार्य इंद्रियार्थ सन्निकर्षोत्पन्नं ज्ञानम् अव्यपदेश्यम् अव्यविचारि व्यवसायात्मकं यत् प्रत्यक्षं लक्षणं विद्यते, तत्र प्रत्यक्ष लक्षणे तत्र भाष्यकारे किं कृतं, तत्र विशेषणत्रय प्रयुक्तं तु अतिव्याप्त्यादि दोष वारणाय इति ते उक्तम्। अर्थात् भाष्यकारे तत्र किं कृतम्, इन्द्रियार्थ सन्निकर्ष उत्पन्नं ज्ञानमेव प्रत्यक्षस्य लक्षणं भवति, अव्यपदेश्य पदेन तत्र शाब्दे अतिव्याप्ति परिहारार्थम् एवञ्च मरुमरीचिकास्तु उदकमिति यद् भानं भवति, तत्र सूर्यकिरण संयोगेन सूर्यप्रकाश संयोगेन तत्र मरुमरीचिकासु उदकं यद् भानं भवति तद् मिथ्याज्ञानं भवति, तत्रापि इन्द्रियार्थ सन्निकर्षः विद्यते। तत्र अतिव्याप्ति वारणाय अव्यभिचारीति पदं तत्र विशेषितमिति सूत्रकारे विशेषितमिति यद् भाष्यकारस्य यो हि या उक्ति विद्यते, एवञ्च तत्र भ्रमवारणाय अव्यभिचारीति पदं भ्रमभिन्नत्वमिति तत्र देयम्। एवञ्च संशयादौ अतिव्याप्ति परिहारार्थं तत्र व्यवसायात्मकं निश्चयात्मकम् इति यद् विशेषितं, परन्तु वाचस्पति मिश्रै तत्र एकं नवीनं व्याख्यानं तैः प्रदत्तं। तत्र तैः उक्तं केवलम् एकमेव विशेषणम् अस्तु, तेन विशेषणेन एव अस्माभिः एवं कर्तुं शक्यते यद् भ्रमेव अतिव्याप्ति परिहारार्थमेव अव्यविचारित्वमिति यत् पदमस्ति तदेव विशेषणम् अस्तु। अन्यत् यद् विशेषणद्वयम् अस्ति तद् विशेषणद्वयम् अर्थात् अव्यपदेश्यम् अथवा तत्र व्यवसायात्मकमिति यत् पदद्वयम् अस्ति तत् पदद्वयं तु प्रत्यक्षस्यैव विभागं निर्दिश्यति इति वक्तुं शक्यते। यतोहि सविकल्पक निर्विकल्पकमिति प्रत्यक्षस्य यद् विभजनद्वयं विद्यते अस्माकं सम्मुखे, तद् विभागस्य प्रथमतया उल्लेखः सूत्रकारैः कृतमिति तत्र टीकाकारे अर्थात् वाचस्पतिमिश्रपादे तत्र स्वीय न्यायवार्तिक तात्पर्य टीका ग्रन्थे एव संसूचितम्। अत एव मन्यतु इदमेव नवीनं व्याख्यानं तत्र वाचस्पतिमिश्रपादैः प्रदत्तं, येन अस्माभिः एवं वक्तुं शक्यते तत्र निर्विकल्पकस्य मात्रस्यैव निर्विकल्पकमात्रस्यैव यथार्थत्वमिति यद् बौद्धानां यो हि सिद्धान्त विद्यते, तस्य सिद्धान्तस्य उपरि आक्षेपः अत्र तु मन्येतु टीकाकारैः कृतं। यतोहि सविकल्पकं ज्ञानमपि भवितुमर्हति, अर्थात् निर्विकल्पकं विना तु सविकल्पक ज्ञानस्य भानं भवितुं नार्हति। यतोहि विशिष्टबुद्ध्यात्मकं यद् ज्ञानं भवति तत्सर्वमेव अस्माकं मते तु निर्विकल्पक ज्ञानं परित्यज्य सर्वमपि ज्ञानं विशिष्टबुद्ध्यात्मकं भवति। तादृश विशिष्टबुद्धेः सम्पादनाय आदौ निर्विकल्पक ज्ञानस्यैव अपेक्षा विद्यते इत्यपि तत्र वाचस्पतिमिश्रैः संसूचितम्। अनेन अस्माभिः तत्र ज्ञायते तत्र अव्यपदेश्य पदेन अर्थात् शब्दानभिधेयत्वेन अस्माभिः अधिगन्तुं शक्यते यद् तत्र निर्विकल्पकं भवति, निष्प्रकारकं ज्ञानम् अर्थात् शब्देन अनभिधेयत्वं भवति, अर्थात् शब्देन प्रतिपाद्येन भवति। किञ्चित् इदमिति वक्तुं शक्यते तत्र विषयत्रयरहितत्वं भवति, अर्थात् प्रकारताख्य जो विषयता एवञ्च संस्कृताख्य विषयता एवञ्च तत्र भवति विशेष्यताख्य विषयता इति विषयतात्रय शून्यत्वे सति तुरीय विषयतात्मकं यद् ज्ञानं भवति तत् निर्विकल्पकं भवति। तत्तु निर्विकल्पकं प्रत्यक्षस्यैव भेदः भवति इति तत्तु अस्माभिः अव्यपदेश शब्देन ग्रहीतुं शक्यते। इदं यत् चिन्तनम् एवञ्च व्यवसायात्मकं ज्ञानं निश्चयात्मकं ज्ञानं भवति तत्तु सविकल्पकात्मकं भवति, अर्थात् विशेषण एकेन विशेषणेनैव तत्र भ्रमादौ अतिव्याप्ति वारयितुं शक्यते। तदर्थमेव अव्यभिचारी पद अस्तु, अन्यथा तत्र तु एवं वक्तुं शक्यते अव्यपदेश्यमिति व्यवसायत्वमिति पदद्वयं तु तत्र प्रत्यक्षस्य भेद प्रतिपादनाय एव पदं प्रदत्तम् इति सूत्रकारस्य आशय इति सूत्राणां बहुवर्थ सूचनादिति यदुक्तं तस्य साधनमपि अत्र वाचस्पतिमिश्रपादैः दिग्दर्शनम् अत्र उपस्थापितम्। अनेन मन्ये तु वाचस्पतिमिश्राणाम् अत्रापि तत्र महान् महत् योगदानं विद्यते इति वक्तुं शक्यते। एवञ्च तत्र अन्यत्रापि एवं वक्तुं शक्यते, यत्र तु अस्माभिः परार्थानुमान क्षेत्रे
एवं मन्यते अत्रापि किं कृतम् आचार्य सूत्रकारी किं कृतं तत्र प्रमाण प्रमेति संशय निर्वचन अवसरे तत्र प्रमाणस्य यद् चातुर्विध्यम् उक्तं तत्रापि अनुमान विषये तु यद् सूत्रकारे उक्तं तत्पूर्वकम् अनुमानं त्रिविधं पूर्ववत् शेषवत् सामान्यतो दृष्टं च इति यद् अनुमानं तत् प्रदर्शितं पुनः मन्येतु तत्र वाचस्पति मिश्राणां एकः प्रश्नः अस्माभिः अत्र तात्पर्यटीका ग्रन्थ अवलोकेन अस्माभिः प्राप्यते किमर्थम् अत्र अनुमानस्य त्रैविध्यम् उक्तं यत्तु यत् कार्यं दृष्ट्वा कारणं दृष्ट्वा कार्यस्य अनुमानं वा कार्यं दृष्ट्वा कारणस्य अनुमानम् अस्माभिः क्रियते मन्ये तु तत्र मेघन्नतिं दृष्ट्वा वृष्टि भविष्यति इति पूर्ववत् अनुमानं भवतु शेषवत् अनुमतिं जलस्रोतसं दृष्ट्वा तु तत्र वृष्टिभूता इति अनुमानं क्रियते एवञ्च सूर्यस्य या गतिमत्वम् अस्माभिः अवलोक्यते अन्मीयते तदपि तत्र तु स्वार्थानुमानपरकं भवति इति अस्माभिः मन्यते परन्तु परप्रतिबोधयितुं कथं तत्र अनुमातुं शक्यते तदर्थम् आचार्यैः किं कृतं हाँ तत्रापि सूत्रकारस्य अभियुक्तिर्विद्यते यत् पूर्वं यद् अनुमानं प्रदत्तम् अर्थात् तत्पूर्वकम् अनुमानं त्रिविधमिति यद् अनुमानसूत्रं तत्र प्रदर्शितं तेन सूत्रेण मन्येतु स्वार्थानुमानस्य एवञ्च अग्रे गत्वा तु यद् अवयवपदार्थस्य ग्रहणं भवति तेन अवयवपदार्थेन यद् अनुमानं भवति तद् अनुमानं तु परार्थानुमानं भवति इति हेतु अत्र सूत्रकाराणां यो हि निर्देशः भवति सूत्रे अर्थात आदौ तु प्रमाणं तदनन्तरं तु अग्रिमे पदार्थरूपेण अवयवस्य ग्रहणं विद्यते तस्यापि संघटनम् अत्र आचार्यै वाचस्पति मिश्रपादे तत्र टीका वार्तिक टीका ग्रन्थे तु तैः प्रतिपादितं संसूचितम् अनेन अन्ये तु एतेषां मनसि अयमेव आशय आसीत् मन्ये तु अत्र अनुमानं द्विविधं भवति स्वार्थानुमानं परार्थानुमानं परंतु शब्दशः तत्र स्वार्थ परार्थ भेदेन तैः न उक्तं परंतु तेषां मनसि इयम् अभियुक्ति आसीत् मन्ये तु अग्रे तु परप्रतिबोधयितुं यद् अनुमानम् अपेक्ष्यते तदर्थं पञ्चानाम् अवयवानाम् उपयोग विद्यते तदपि तत्र वार्तिककारे संसूचितम् एवञ्च मन्ये तु अस्माकं शास्त्रेषु जीवन्मुक्ति एवं विधेयमुक्ति इति प्रायशः अस्माभिः नावलोक्यते परन्तु वार्तिककारे निःश्रेयसपदेन तत्र परनिःश्रेयसम् अपरनिःश्रेयसम् इति मुक्ते दैविध्यं प्रतिपादितं तदपि अत्रापि वाचस्पति मिश्रैः तथापि तत्र तु प्रकारान्तरेण संसूचितम् अत्र उत्कर्षमुक्तेः एवं च अपकर्षमुक्तेः इति वाक्यद्वयेन तैः तत्र संसूचितम् अर्थात् जीवानां या मुक्तिर्भवति अर्थात योग समाधिना या मुक्तिर्भवति सा मुक्ति जीवन मुक्तिर्भवतु परंतु ऋते ज्ञाना न मुक्ति इत्यादि श्रुति वाक्यं यदस्ति तस्य श्रुते साधन में व्यवस्थापनाय तत्रापि परमुक्ति तु अग्रे भविष्यति इति अर्थात तत्त्वज्ञानेन अर्थात मिथ्यादिज्ञानेन नाशेन तत्र एकविंशति दुःख ध्वंसेनैव मोक्षर्भवति इति तैः सूचितम् एवञ्च तदत्यन्त विमोक्ष अपवर्ग इति सूत्रं यदस्ति नैयायिकानां तत्र तत्पदेन तत्र तदत्यन्त नाम एकविंशति दुःखानाम् आत्यन्तिक निवृत्तिर्मोक्ष भवति इति यत् अस्ति तदपि तत्रापि तैः किं कृतम् एकविंशति दुःखानामपि ग्रहणं यद्यपि वार्तिककारे संकेतरूपेण उक्तं तथापि अत्र परिष्कृतरूपेण तत्र षड्ज्ञानानां षडिन्द्रियाणां षड्विषयाणां सुखदुःख शरीराणाम् एव ग्रहणं भवति अपि तेऽपि तत्र सूचितं तत्रापि युक्तिर् शङ्का उदेति नैयायिकानां मते तु मनसा अणुत्वं स्वीक्रियते नित्यत्वं स्वीक्रियते तर्हि मनसा अणुत्वं नित्यत्वं यदि स्वीक्रियते तर्हि एकविंशति दुःखेषु तत्र मनसः अपि ग्रहणं भवति चेत् तर्हि मनसा नित्यत्वात् कथं तस्य ध्वंस भवितुम् अर्हति तत्रापि वाचस्पतिमिश्राणाम् इयं युक्ति तत्र विद्यते तत्र मनसः पदेन तत्र आत्मनः संयोगस्यैव ग्रहणं यतोहि पंच इन्द्रिये षड् इन्द्रियेषु मनसा नित्यत्वात् तस्य ध्वंस भवितुं नार्हति तत्र आत्मनः संयोग पदेन अर्थात् मनपदेन तत्र आत्मनः संयोगः ग्रहीतुं शक्यते संयोगस्तु अनित्य भवति न्याय संप्रदाये यद्यपि भट्टादि संप्रदाये संयोगस्य नित्यत्वं स्वीक्रियते परन्तु अस्माकं सिद्धान्ते तु संयोगस्य एव अनित्यत्वं स्वीक्रियते तर्हि संयोगस्य नाशः भवति अत एव तत्र षड् इन्द्रियेषु मनः पदेन तत्र तु
तत्र आत्मन संयोगस्यैव ग्रहणं भवति इति नवीनं यद् उपपादनं भारतीय टीकाकारी कृतं वाचस्पतिमिश्रैः तदपि मन्ये तु सर्वथा अस्माकं प्रेरणामूलकं भवति इति वक्तुं शक्यते। एवञ्च तत्रापि तैः अन्यदपि सङ्केतनं तत्र कृतं यद् एकविंशति दुःखेषु तत्र सुखस्यापि ग्रहणं भवति। सुखं तु दुःख विपरीतं भवति, तर्हि सुखस्य कथं तत्र ग्रहणं भवति तदर्थं तैरपि तत्र संसूचितं। मन्ये तु वार्तिककारम् आशयम् उररीकृत्य तैः तत्र विचारः प्रस्तुतः। यतोहि प्रतिज्ञावाक्ये मङ्गलाचरणे एव तैः तत्र उक्तम् इच्छामि किमपि पुण्यं दुस्तर कुनिबंध पंकमग्नानाम् उद्योतकर गवीनाम् अतिजरतीनां समुद्धरणात्। अर्थात तेन तत्र किम् उक्तं यदा तु बौद्धानां तर्केण कुतर्केण कबलिता अस्माकं इयं वैदिक परंपरा तर्हि तत्रापि उद्योतकरैः दिग्नागादि प्रवृत्तीनां बौद्धानां मतखण्डनाय यद् यादृशं चिन्तनं तैः प्रकाशितं तस्य चिन्तनस्य समुद्धरणाय अत्र तु वाचस्पतिमिश्राणां या प्रवृत्तिर्भवति सा प्रवृत्तिः सर्वथा तु श्लाघ्या भवति इति निश्चप्रजं वक्तुं शक्यते। एवञ्च तत्र परार्थानुमानं वा भवतु स्वार्थानुमानं वा भवतु तत्रापि तैः किं कृतं सुखं वा दुःखं भवति तर्हि सुखमपि तत्र सांसारिकं सुखं भवति इति तैः तत्र उक्तम्। अर्थात् एकविंशति दुःखेषु यस्य सुखस्य यद् ग्रहणं भवति तत् सुखं तु सांसारिकं सुखं भवति, सांसारिकं सुखमपि दुःखात्मकं भवति। तेन अस्माभिः किं कर्तुं शक्यते तस्य अपसरणं कर्तुं शक्यते। तादृशस्य दुःखात्मकस्य सुखस्य यदा तु ध्वंसः न भवति, यावत्कालपर्यन्तं ध्वंसः न भवति तावत्कालपर्यन्तम् अस्माकं मुक्तिर्न भवति इति विचिन्त्य ते तत्रापि तत्र उक्तम् एकविंशति दुःखानामेव ध्वंसेनैव मोक्षस्य प्राप्तिर्भवति इति। अत्रापि मन्ये तु आचार्याणां विशिष्टं योगदानम् अस्माकं कृते तु प्रदत्तम् आचार्यैः वाचस्पतिमिश्रैः इदमपि तत्र निश्चप्रचं वक्तुं शक्यते। एवञ्च तत्र अन्यदपि वक्तुं शक्यते। तत्र प्रतिज्ञादि पंचानाम् अवयवत्वम् अस्माभिः स्वीक्रियते। अर्थात् प्रतिज्ञा हेतु उदाहरण उपनय निगमनानि पंच अवयवाः सन्ति इति नैयायिकानां यो हि सिद्धान्त विद्यते तस्य सिद्धान्तस्य उपरि एकं नवीनं व्याख्यानं तत्र वाचस्पतिमिश्रैः तत्र प्रदत्तं। मन्ये तु इदमपि नवीनं भवति। तत्र न केवलं बौद्धानामेव मतानाम् एव अपाकरणं कृतम्, अपि च अन्येषां तत्र मीमांसकानाम् अर्थात् आदित्रयो वा भवतु अन्तिमत्रयो वा भवतु ये अवयवाः सन्ति तेषां मतानां खण्डनमपि तैः तत्र भारतीयटीकाग्रन्थे तैः कृतम्। अर्थात् त्रय अवयवेन अस्माभिः परार्थानुमिति कर्तुं न शक्यते। अवयवत्रयेन अन्तिम अवयवत्रयेन वा भवतु अर्थात् प्रतिज्ञा हेतु उदाहरणमिति अवयवत्रयेण वा भवतु उदाहरण उपनयन निगमने अवयवत्रयेण वा भवतु एतदपि तत्र खण्डनं तैः आचार्यैः तत्र कृतं। मन्ये तु अत्र तु आचार्यैः किं कृतम् अत्र त्रय अवयवानां खण्डनं निराकरणं कृतं। पुनश्च तत्र अन्येषु ग्रन्थेषु अर्थात् अन्य शास्त्रान्तरेषु व्याख्यानवेलायां तु तेषामेव तत्र अभिरुचिर्भवति अवयवत्रये। इदमपि तत्र आचार्याणां महत् योगदानं विद्यते, चिन्तनकौशलं विद्यते। एवञ्च अर्थात् तदा तु किम् आसीत् आचार्याणां साधनम् आसीत्, साध्येव लक्ष्यं नासीत्। अर्थात् साधनं कर्तव्यं, साधनेन चिन्तनं मननम् एवं निदिध्यासनं कर्तव्यमिति मनसि निधाय तैः विषयाणाम् अर्थात् येषु शास्त्रेषु यादृशं विषयनं चिन्तनं विद्यते तस्य पुनः चिन्तनं कृत्वा मननं कृत्वा एव आचार्यैः नवीनं तत्त्वं नवनीतम् अस्माकं कृते प्रदर्शितम्। अतएव आचार्याणां कृते तु अस्माभिः उच्यते सर्वतन्त्र स्वतन्त्रः वाचस्पतिमिश्राः। एतदपि मिश्राणामेव तत्र गौरवास्पदम् अस्माभिः अवलोक्यते। अत्रापि तैः कृतं पंचवायवेन एव परार्थानुमिति सम्भवति इति तत्र सङ्केतितम्। एवञ्च आचार्याणां यद् महत् योगदानं विद्यते तत्र अष्टाविंशत्युत्तर पंचशतके सूत्रात्मके ग्रन्थे केषां सूत्राणां कुत्र कुत्र प्रवृत्तिर्भवति
तद्विषयम् उदरीकृत्य अत्र न्यायसूची निबन्धः इति ग्रन्थः तैः प्रकाशितः। मन्ये तु आगन्तुकानाम् अन्तेवासीनां तु महान् उपकारः भविष्यति इत्यत्र नास्ति विचिकित्सा। तत्र तु निर्वचनं तैः सूचीग्रन्थे तैः कृतं। तत्रापि तैः किं कृतं, नमामि धर्मविज्ञान वैराग्यैश्वर्यशालिने निचये वाग्विशुद्धीनाम् अक्षपादाय तायिने अक्षपाद प्रणीतानां सूत्राणां सार्वबोधिका श्रीवाचस्पति मिश्रेण मया शुभि विधास्यते इति मंगलाचरणे तैः उक्तम्। एवं च अन्तिमे तैः किं कृतं, यद अलम्बि किमपि पुण्यं दुस्तर कुनिबंध पंक मग्नानां श्री गौतम सुगवीनाम अतिजरतीनां समुद्धरणात् अत्रापि तत्र किं कृतं, वार्तिककारस्य अर्थात अक्षपादे यत् प्रोक्तं तदुपरि भाष्यकारे यत् व्याख्यानं भाष्यात्मकं व्याख्यानं प्रदत्तम् एवं च तदुपरि वार्तिककाराणां यत् चिन्तनम् अस्ति तत् चिन्तनस्य समुद्धरणाय मन्ये तु अत्र न्यायवार्तिक तात्पर्य टीकाग्रन्थः आचार्यैः उपस्थापितः। एवं च तेन किं भवति तर्हि अनेन किं भवति, अनेन कार्येन किं भवति इति तैः संसूचितं। संसार जलधिसेतौ वृषकेतौ सकल दुःख समहेतौ एतस्य फलम अखिलम अर्पितम एतेन प्रियतामिषः। अर्थात संपूर्णं जीवनम् अस्माकं यत् जीवनं भवति तत् दुःखायतनं भवति। अर्थात तद् परित्यज्य केवलं प्रिय मन ईश्वर एव मतिरस्तु, ईश्वरस्य प्रियतां प्राप्तिं भवतु इति विचिन्त्य एव न्यायसूची निबंध ग्रन्थः तैः प्रतिपादितम्। एवं च तत्र यत् करोषि जदस्नासि इत्यादिकं यद् वाक्यमस्ति तद् वाक्यम् उदरीकृत्य तत् सर्वं भगवते एव अर्पणं कृतम्। इदमपि आचार्याणां केवलं लावण्यमय कौशलम् अस्माभिः परिलक्ष्यते। अन्ये तु आचार्याणां वाचस्पति मिश्राणां विषये तु केवलं तु अनेन क्रमेण वक्तुं न शक्यते। तादृशग्रन्थस्य अधिकम् आलोडनम् अपेक्षते, तद् आलोडनमपि भवतु। वाचस्पति मिश्राणां यद् अवदानं भवति तादृशम् अवदानं विलिख्य अस्माभिः यद् आभाणकं श्रूयते सर्वतन्त्र स्वतन्त्रः वाचस्पति मिश्रा यद् उच्यते तत्तु सर्वथा सत्यमेव वक्तुं शक्यते। एतदेव उक्त्वा अत्रैव उपरमामि। धन्यवादः। नमो नमः। Thank you very much, Professor Vishnupada Mahapatraji. Usually when a talk happens in Sanskrit, I usually give an English summary of the talk. But every time I say when Shastra scholars give a Sanskrit talk, it is very hard to translate it into English, mainly because it is very dense with the detail. Every minute detail cannot be translated. If I have to do it, I have to give the equally long talk in English also. So I can only say briefly as a summary that Professor Mahapatra was successfully able to show that Vachaspati Mishra ji, throughout his talk he was referring to him as Tikakara, because actually his work is a tika on the earlier work, and so he was referring to him as Tikakara. And with the three different evidences, he was showing that there was a great influence of Vachaspati Mishra Mahodaya on Navya Nyaya also. In one respect, he showed that Gangesha was directly borrowing from Vachaspati Mishra, and in some other instances, he was showing that Vachaspati Mishra was influencing Udayana, and through Udayana, actually Udayana was sowing the seeds of Navya Nyaya. That is already established, is what Professor Mahapatra was saying, that there are seeds of Navya Nyaya already in Udayana, and those seeds are coming from Vachaspati Mishra only. He was showing with examples, and he was showing how the elaboration about Pratyaksha Pramana has so many details in which Vachaspati Mishra actually goes into very clever and very subtle explanations of the Savikalpa Vikalpa
etc. details, and he very subtly and very cleverly shows, Vachaspati Mishra shows that why there is no requirement of other ways of explaining than what is already available in the form of Visheshya Visheshana Bhava. So he says that the Visheshya Visheshana Bhava is sufficient. Already it is already there, so there is no other requirement. So with all such examples, he went on showing that he is highly innovative. Vachaspati Mishra is highly innovative in his Tika, and at every point he is contributing innovative ideas. That is the reason why he has been called Sarvatantra Swatantra. And he, with all such proofs, established that the title Sarvatantra Swatantra to Vachaspati Mishra is very much justifiable, and a list of all his contributions. For example, a book composed by him on Nyaya Suchi also, and which is very useful for students. He says that it is actually for younger students of Nyaya, such compendiums of index. It is an index-like book. So such indexing books are very useful for younger students of Nyaya. So all such work show that he had a great compassion towards the next generation also, and he contributed to people later, and he sowed the seeds of Navya Nyaya, and he clarified many things with regard to where there is a scope for doubt. And with all such proofs, he established how the Sarvatantra Swatantratva of Vachaspati Mishra is very much justifiable. Thank you very much, sir, for sir, your wonderful contribution. Sir, 1 minute more. Yeah. अस्माकं न्यायशास्त्रे आचार्यशब्देन उदयनाचार्यस्य ग्रहणं भवति। टीकाकार शब्देन तु वाचस्पति मिश्रस्य, मणिकार तु गंगेशोपाध्यायस्य, एवञ्च उपाध्याय पदेन तु यज्ञपति उपाध्यायस्य, मिश्र पदेन तु पक्षधर मिश्रस्य। इयं सरणी अस्माकं शास्त्रे तु विद्यते। अतएव टीकाकार शब्देन सर्वथा एव मिश्रस्य, वाचस्पति मिश्रस्य एव ग्रहणं भवति। तदेव मयोक्तम्। For the benefit of the common audience who do not have this kind of tradition, tradition, तदेव मयोक्तम्। धन्यवादाः। ठीक है, धन्यवाद, प्रणमामि।